श्री परमात्मने नमः। श्रीमद् भगवत गीता अष्टमो अध्याय अक्षरा ब्रह्म योगा। अर्जुन उवाच किमिताद ब्रह्म किमाध्यात्मं किं कर्म पुरुषोत्तमम् अधिभूताञ्च किं प्रक्ताम् अधिदैवं किमुच्यते अधियज्ञा कथां कुअत्र देहेऽस्मिन् मधुसूदना प्रयाणकाले च कथां ज्ञोषि नियतात्मभिः। श्रीभगवानुवाच अक्षरां ब्रह्म परमां स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकारो विसर्ग कर्म संगीतः अधिभूतं स्खरो भाव पुरुषाश्चाधिदैवताम् अधियज्ञो अहमेवत्र देहे देहभृताम्बरा अंतकाले च मामेव स्मरान् मुक्त्वा कलेवराम् यः प्रयाति सा मद्भावम् याति नास्तत्र संशयः। यां यां वापि स्मरन् भावं त्याजत्यन्ते कलेवराम् तां मामेवैति कौन्तेय सदा तद्भावभावितः। तस्मात् सर्वेषु कालेषु मामनुस्मरायुध्य च मयि अर्पिता मनोबुद्धिर्मामे वैश्यस्य संशयाम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमां पुरुषां दिव्यां याति पार्थानुचिन्तयान् कविं पुराणमनुशासिताराम् अनौरणीयां समनुस्मरेद् यः सर्वस्य धातारमचिन्तरूपाम् आदित्यवर्णां तमसा परस्तात् प्रयाणकाले मनसा चलेन भक्ता युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सातां परां पुरुषामुपैति दिव्याम् यदक्षरां वेदविदो वदन्ति विशन्ति यतयो वीतरागः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदां संग्रहेण प्रवक्ष्ये। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मुद्रा ध्यायात्मान प्राणमस्थितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरान् यः प्रयाति त्याजन् देहं स याति परमां गतिम् अनन्यचेता सततं युमां शरति नित्यशः तस्याहं सुलभ पार्थ नित्यायुक्तस्य योगिनः मामुत्पेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः सां सिद्धिं परमां गताः आब्रह्म भुवनान् लोका पुनरावर्तिनो अर्जुन मामुत्पेत्य तु कौन्तेय पुनर्जन्म न विद्यते।
सहस्रायुग पर्यन्तं अहर्यत् ब्राह्मणो विदुः रात्रियुग सहस्रान्तं तेहोरात्रा विदो जनाः अव्यक्ताद् व्यक्तया सर्वा प्रभवन्त्या हरागमे रात्रागमे प्रलीयन्ते तत्रैवाव्यक्ता संज्ञके भूतग्राम स एवायां भूत्वा भूत्वा प्रलीयते रात्रागमे यावस पार्थ प्रभवत्या हरागमे परस्तस्मात्तु भावयन्यात् अव्यक्तो यव्यक्तात् सनातनः या सा सर्वेषु भूतेषु न स्यात्सु न विनश्यति अव्यक्तो वाक्सरा इत्युक्ता स्तमाहु परमां गतिं यां प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषा सा पर पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततां यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्ला षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्राह्म विदो जनाः धूमो रात्रिस्तथा कृष्ण षण्मासा दक्षिणायनं तत्र चान्द्रमसां ज्योतिर्योगी प्राप्य निवर्तते शुक्ला कृष्णे गतिहेते जगत शाश्वतमते एकया जातनावृत्तिर्मन्नया वर्तते पुनः नैते श्रीति पार्थ जानान् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगायुक्तो भवार्जुन वेदेषु यज्ञेषु तपःसु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्तेति तत् सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्याम् ॐ तत्सत् इति अक्षरा ब्रह्म योग नाम अष्टमो अध्यायः सम्पूर्णम्। ॐ